श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమ స్కంధ పరిచ్ఛేదము 59వ దశకము వేణుగానము. త్వద్వపుర్నవకలాయ కోమలం ప్రేమదోహనమశేషమోహనం బ్రహ్మతత్వపరచిన్ముదాత్మకం వీక్ష్య సమ్ముముహురన్వహం స్త్రియః మన్మథోన్మథితమానసాః క్రమాత్ त्वद्विलोकनरतास्ततस्ततः गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनाळिकाम् मारबाणधुतखेचरीकुलम् निर्विकारपशुपक्षिमण्डलम् द्रावणञ्च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम् वेणुरन्ध्रतरलाङ्गुलीदळम् ताळसञ्चलितपादपल्लवम् तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरीः खगमृगान् पशूनपि त्वत्पदप्रणयिकाननं च ताः धन्य धन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत्याकुला मुहुरिमाः समामुहन् प्रत्यहञ्च पुनरित्थमङ्गनाः चित्तयोनिजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्न तस्यान्न वा स्यात् तासां त्वेकं तद्वयं लब्धमासीद् भाग्यं भाग्यं पाहि मां मारुतेश। श्रीहरये नमः।